वेदान्तवाक्येषु सदा रमन्तो वेदान्तवाक्येषु सदा रमन्तो भिक्षान्नमात्रेण चतुष्टिमन्तः भिक्षान्नमात्रेण चतुष्टिमन्तः न शोकमन्तः करणे चरन्तः न शोकमन्तः करणे चरन्तः कौपीनवन्तः खलु भाग्यवन्तः कौपीनवन्तः खलु भाग्यवन्तः। मूलं तरोः केवलम् आश्रयन्तः पाणिद्वयं भोक्तुम् आमन्त्रयन्तः पाणिद्वयं भोक्तुम् आमन्त्रयन्तः कन्थामिव श्रीमपि कुत्सयन्तः कन्थामिव श्रीमपि कुत्सयन्तः कौपीनवन्तः खलु भाग्यवन्तः कौपीनवन्तः खलु भाग्यवन्तः। स्वानन्दभावे परितुष्टिमन्तः सुशान्त सर्वेन्द्रियवृत्तिमन्तः आहर्निशं ब्रह्मसुखे रमन्तः आहर्निशं ब्रह्मसुखे रमन्तः कौपीनवन्तः खलु भाग्यवन्तः कौपीनवन्तः खलु भाग्यवन्तः। देहादिभावं परिवर्तयन्तः देहादिभावं परिवर्तयन्तः आत्मानमात्मन्यवलोकयन्तः आत्मानमात्मन्यवलोकयन्तः नान्तं न मध्यं न बहिः स्मरन्तः नान्तं न मध्यं न बहिः स्मरन्तः कौपीनवन्तः खलु भाग्यवन्तः कौपीनवन्तः खलु भाग्यवन्तः। ब्रह्माक्षरं पावनमुच्चरन्तो। ब्रह्माक्षरं पावनमुच्चरन्तो। ब्रह्माहमस्मीति विभावयन्तः। ब्रह्माहमस्मीति विभावयन्तः। भिक्षासिनो दिक्षु परिभ्रमन्तः। दीक्षासिनो दिक्षु परिभ्रमन्तः। कौपीनवन्तः खलु भाग्यवन्तः। कौपीनवन्तः खलु भाग्यवन्तः। कौपीनवन्तः खलु भाग्यवन्तः।